श्रीमते रामानुजाय नमः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं मा स्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्त्वोत्थिष्टपरन्तप अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरुनः त्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके गुरुनः त्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके गुरुनः त्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः याने वहत्वा न जिजीविषामः ते वस्थिताः प्रमुखे धार्दराष्ट्राः याने वहत्वा न जिजीविषामः ते वस्थिताः प्रमुखे धार्दराष्ट्राः
याने वहत्वा न जिजीविषामः देव स्थिताः प्रमुखे धार्दराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप नयोत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः नयोत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः नयोत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः प्रहसन्निव भारत तमुवाच हृषीकेशः प्रहसन्निव भारत तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच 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 अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासुंश्च नानुशोचन्ति पण्डिताः गतासु न गतासुंश्च नानुशोचन्ति पण्डिताः गतासु न गतासुंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः
न चैव न भविष्यामः सर्वे वयमतः परम् न चैव न भविष्यामः सर्वे वयमतः परम् न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत आगमापायिनो नित्याः तां स्थितिक्षस्व भारत आगमापायिनो नित्याः तां स्थितिक्षस्व भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समधुःखसुखं धीरं सोऽमृतत्वाय कल्पते समधुःखसुखं धीरं सोऽमृतत्वाय कल्पते समधुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावः न भावो विद्यते सतः नासतो विद्यते भावः न भावो विद्यते सतः नासतो विद्यते भावः न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशितो तद्विद्धि येन सर्वमिदं ततम् अविनाशितो तद्विद्धि येन सर्वमिदं ततम् अविनाशितो तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत ययेनं वेति हन्तारं यश्चैनं मन्यते हतम् ययेनं वेति हन्तारं यश्चैनं मन्यते हतम् ययेनं वेति हन्तारं यश्चैनं मन्यते हतम्
उभौ तौ न विजानीतः नायं हन्ति न हन्यते उभौ तौ न विजानीतः नायं हन्ति न हन्यते उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे अजो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे अजो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं ययेन मजमव्ययम् वेदा विनाशिनं नित्यं ययेन मजमव्ययम् वेदा विनाशिनं नित्यं ययेन मजमव्ययम् कथं सपुरुषः पार्थकं घातयति हन्तिकम् कथं सपुरुषः पार्थकं घातयति हन्तिकम् कथं सपुरुषः पार्थकं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्धन्ति शस्त्राणि नैनं दहति पावकः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थानुः अचलोऽयं सनातनः नित्यः सर्वगतस्थानुः अचलोऽयं सनातनः नित्यः सर्वगतस्थानुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि
तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अध चैनं नित्यजातं नित्यं वामन्यसे मृतम्। अथ चैनं नित्यजातं नित्यं वामन्यसे मृतम्। अथ चैनं नित्यजातं नित्यं वामन्यसे मृतम्। तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत। अव्यक्तनिधनान्येव तत्र कापरिदेवना। अव्यक्तनिधनान्येव तत्र कापरिदेवना। अव्यक्तनिधनान्येव तत्र कापरिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यशृणोति श्रुत्वाप्येनं वेदन चैव कश्चित्। आश्चर्यवच्चैनमन्यशृणोति श्रुत्वाप्येनं वेदन चैव कश्चित्। आश्चर्यवच्चैनमन्यशृणोति श्रुत्वाप्येनं वेदन चैव कश्चित्। देही नित्यमवध्योऽयं देहे सर्वस्य भारत। देही नित्यमवध्योऽयं देहे सर्वस्य भारत। देही नित्यमवध्योऽयं देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि। स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि। स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि। धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते। धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते। धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम्। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम्। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम्। सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम्।
सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततस्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि ततस्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि ततस्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तबाहिताः अवाच्यवादांश्च बहून् वदिष्यन्ति तबाहिताः अवाच्यवादांश्च बहून् वदिष्यन्ति तबाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषा ते भिहिता सांख्ये बुद्धिर्योगे त्विमां शृणु येषा ते भिहिता सांख्ये बुद्धिर्योगे त्विमां शृणु येषा ते भिहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि
बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमणाशोऽस्ति प्रत्यवायो न विद्यते नेहाभिक्रमणाशोऽस्ति प्रत्यवायो न विद्यते नेहाभिक्रमणाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनां बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनां बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः वेदवादरताः पार्थ नान्यदस्तीति वादिनः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानस्वर्गपरा जन्मकर्मफलप्रदा कामात्मानस्वर्गपरा जन्मकर्मफलप्रदा कामात्मानस्वर्गपरा जन्मकर्मफलप्रदा क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते व्यवसायात्मिका बुद्धिः समाधौ न विधीयते व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके यावानर्थ उदपाने सर्वतः सम्प्लुतोदके यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः
तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि योगस्तः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगाद् धनञ्जय दूरेण ह्यवरं कर्म बुद्धियोगाद् धनञ्जय दूरेण ह्यवरं कर्म बुद्धियोगाद् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नाते यदा स्थास्यति निश्चला श्रुतिविप्रतिपन्नाते यदा स्थास्यति निश्चला श्रुतिविप्रतिपन्नाते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि समाधावचला बुद्धिस्तदा योगमवाप्स्यसि
समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव। स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव। स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव। स्थितदिः किं प्रभाषेत किमासीत व्रजेत किम्। स्थितधीः किं प्रभाषेत किमासीत व्रजेत किम्। स्थितधीः किं प्रभाषेत किमासीत व्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान्। प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान्। प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान्। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वत्राणभिस्नेहः तत्तत्प्राप्य शुभाशुभम्। यः सर्वत्राणभिस्नेहः तत्तत्प्राप्य शुभाशुभम्। यः सर्वत्राणभिस्नेहः तत्तत्प्राप्य शुभाशुभम्। नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः। इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः। विषया विनिवर्तन्ते निराहारस्य देहिनः। विषया विनिवर्तन्ते निराहारस्य देहिनः। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः।
इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः तानि सर्वाणि संयम्य युक्त आसीत मत्परः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशुः बुद्धिः पर्यवतिष्ठते प्रसन्नचेतसो ह्याशुः बुद्धिः पर्यवतिष्ठते प्रसन्नचेतसो ह्याशुः बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोऽनुविधीयते इन्द्रियाणां हि चरतां यन्मनोऽनुविधीयते इन्द्रियाणां हि चरतां यन्मनोऽनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि
तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानिशा सर्वभूतानां तस्यां जागर्ति संयमी यानिशा सर्वभूतानां तस्यां जागर्ति संयमी यानिशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जाग्रति भूतानि सानिशा पश्यतो मुनेः यस्यां जाग्रति भूतानि सानिशा पश्यतो मुनेः यस्यां जाग्रति भूतानि सानिशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी तद्वत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी तद्वत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति निर्ममो निरहङ्कारः स शान्तिमधिगच्छति निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ஆழ்வாரின் பெருமானார் ஜீயர் திருவடிகளே சரணம் ஆச்சாரியன் திருவடிகளே சரணம்.